ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तो ष्टूयमानोऽप्यगुणो विभ्रुजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमा ध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं ऋदोर्प्। ऋवर्णान्तात् उवर्णान्तात् च अप् भवति अकर्तरिकारके भावे इत्यादिषु अर्थेषु। तत्र करः गरः शरः यवः लवः स्तवः पवः इत्यादीनि उदाहरणानि साधितानि। ततः वृक्षासनयोर्विष्टरः इति षत्वविधायकं सूत्रं पठितम्। अनयोर्विपूर्वस्य स्त्रः षत्वं निपात्यते। विष्टरो वृक्षः आसनञ्च। अत्र स्त्रीधातोः ऋदोरपित्यनेन अप् भवति। तत्सम्बद्धम् इदं षत्वं, यद्यपि षत्वविधायके शास्त्रे तथा किमपि नास्ति, परन्तु षत्वविधायके शास्त्रे अपः अपेक्षा नास्ति। तत्र तु विपूर्वकात् परतः स्त्री इति धातुः अपेक्षितः, तावदेव। ततः ग्रहवृदृनिश्चिगमश्च इति अग्रिमं सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। यत् ग्रह वृदृ निपूर्वकः ची गम् एतेभ्यः धातुभ्यः अप् प्रत्ययः भवति। घञचोरपवादः इति तत्र उक्तम्। ग्रहः वरः दरः निश्चयः गमः इमानि उदाहरणानि दृष्टानि। ततः वशिरण्योरुपसङ्ख्यानम् इति अग्रिमं अग्रे तत्र वार्तिकं पठितम्। नाम सूत्रे अनयोः अपि उपसङ्ख्यानं वचनं कर्तव्यं। वशः रणः इति उदाहरणद्वयं पठितं। ततः घञ्यर्थे कविधानम् इति वार्तिकमग्रे पठितं। घञ्यर्थे कप्रत्ययस्य विधानं कर्तव्यं। तत्र स्थास्नापाव्यधिहनि युध्यर्थम् अत्र ये स्थादयः परिगणिताः तेभ्यः इति भावः। प्रस्थः विघ्नः इत्यादीनि उदाहरणानि, अन्यानि चापि उदाहरणानि प्रश्नः प्रपा ततः आविध्यन्ति अस्मिन् इति आविधम् इत्यादीनि च रूपाणि दृष्टानि। तदनन्तरं तत्र द्वित्वप्रकरणे के क्रियादीनामिति वक्तव्यम् इति वार्तिकं पठितं। चक्रं चिक्लिदं चङ्क्रमः चक्नसः इत्यादिषु अनेन वार्तिकेन सूत्रैः अप्राप्तं द्वित्वं विहितम्। ततः उपसर्गेदः इति अग्रिमं सूत्रमस्माभिः पठितम्। उपसर्गे उपपदे अदधातोः अप् इति प्रत्ययः भवति। घञपोश्च इति अग्रिमं सूत्रं पठितं। तेन उक्तम् अदेः घस्ल इति आदेशः स्यात् घञ् अपि च घञ् प्रत्यये अपि च प्रत्यये प्रघसः विघसः उपसर्गे तु न भवति। उपसर्गः यदि नास्ति तदा तु घञ् एव भवति। घासः इति। ततः नौण च इति अग्रिमं सूत्रं पठितं। नि इति उपपदे सति अदधातोः णप्रत्ययः अप् प्रत्ययः च भवति। न्यादः निघसः इति उदाहरणद्वयं तत्र अस्माभिः पठितं। ततः व्यधजपोरनुपसर्गे इति अग्रिमं सूत्रं पठितं। तत्र व्यधधातोः जपधातोः च अनुपसर्गे सति अनुपसर्गे उपपदे सति उपसर्गः नापेक्षितः। अप् इति प्रत्ययः भवति। व्यधः जपः उपसर्गे तु आव्याधः उपजापो मन्त्रभेदः इति भवति। भावे अकर्तृचकारके इत्यादयः एव अर्थाः अत्र सर्वत्र सूत्रेषु विवक्षिताः सन्ति। स्वनः सौरभा इति अग्रिमं सूत्रं पठितं। तत्र
स्वन इति धातोः हस इति धातोः च विकल्पेन अप इति प्रत्ययः भवति पक्षे घञ् भवति। अर्थाः तु पूर्वोक्ताः एव। स्वनः स्वानः हसः हासः ततः उक्तम् अनुपसर्गे इत्येव। प्रस्वानः प्रहासः इति च उदाहरणद्वयं तत्र पठितम्। ततः यमः समुपनिविशु च इति अग्रिमं सूत्रं पठितम्। समुपनिविषु उपसर्गेषु उपपदभूतेषु यमधातोः अब्विकल्पेन भवति। संयमः संयामः उपयमः उपयामः नियमः नियामः वियमः वियामः यमः यामः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः नौगदनदपठस्वनः इति अग्रिमं सूत्रं पठितं। नौ परतः गदादिभ्यः अब्विकल्पेन भवति। तद् भावादिषु अर्थेषु अब्वा स्यात् निगदः निगादः निनदः निनादः निपटः निपाठः निस्वनः निस्वानः इमानि उदाहरणानि तत्र दृष्टानि। ततः तत्र अग्रिमं सूत्रं पठितं। क्वणो वीणायाञ्च नावनुपसर्गे च वीणाविषयाच्च क्वणतेः अब्वा स्यात् इति सूत्रस्य अर्थः दृष्टः। वीणाग्रहणं प्राद्यर्थं निक्वणः निक्वाणः क्वणः क्वाणः वीणायान्तो प्रक्वणः प्रक्वाणः इति इमानि उदाहरणानि तत्र साधितानि। ततः इमानि सूत्राणि च तत्र पठितानि गते पाठे। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र यमः समुप सम् उप नि वि येषां द्वन्द्वः चकारादनुपसर्गे इति समुच्चीयते। तदाह येष्वनुपसर्गे चेति गदनदपठस्वन येषां द्वन्द्वः अव्वेति शेषपूर्णमिदं। क्वणोवीणायाञ्च नाविति नौ उपपदे च तदितरस्मिन्नुपसर्गे असति च वीणा विषयाच्चेत्यर्थः। ननु क्वणश्चेत्येतावता नौ उपसर्गे च क्वणः अव्वेत्यर्थलाभात् वीणाविषयादपि क्वणः सिद्धेः। वीणायामिति व्यर्थमित्यतः वीणाग्रहणं प्राद्यर्थं सोपसर्गार्थमिति इत्यर्थः। इति एतावत् पर्यन्तः व्याख्यायाः भागः गते पाठे अस्माभिः पठितः। अयम् अस्मत्क्रमे उत्तरकृदन्तप्रकरणस्य अष्टमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उत्तरकृदन्तप्रकरणस्य नवमः पाठः अग्रे आरब्धः भवति। अत्र पाठे सर्वादौ अग्रिमं सूत्रम् अस्माभिः यत् पठ्यमानं वर्तते तद् भवति एवं। व्याख्याता तत्र इङ्गितं करोति। नित्यं पणः इति कथयति। मूले यदि पश्यामः तर्हि तत्र सूत्रं दृश्यते। नित्यं पणः परिमाणे इति। तत्र नित्यमिति प्रथमान्तं भवति। क्रियाविशेषणानां प्रथमान्तमपि द्वितीयान्तमपि तत्र मतभेदेन भवति। क्रियाविशेषणमिदं पणः इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तं। परिमाणे इति सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक् तत्र सूत्रार्थः द्रष्टव्यः वर्तते। प्रकृते भावे अकर्तृचकारके इति रुदोरपित्यतः अप् धातोः प्रत्ययः परश्च एते अनुवर्तन्ते। व्याख्याता कथयति अबितिशेषः। मूले उक्तं खलु अप् स्यात्
शेषपूर्णेन सः सूत्रार्थः उक्तः इति भावः। व्याख्याता कथयति पणव्यवहारे इत्यस्मात् नित्यम् अप् स्यात् परिमाणविशेषे गम्ये इत्यर्थः। नित्यग्रहणात् वा ग्रहणं निवृत्तं। तत्र विभाषा इति यदनुवर्तते स्म स्वनः सोर्वा इत्यतः तद् अत्र न सम्बध्यते नित्यग्रहणसामर्थ्यात्। एवं खलु। मूलकपणः इति उदाह्रियते। एवं खलु। तत्र मूलक इति उपपदात् अथवा मूलकस्य पणः इति षष्ठीसमासः अपि कर्तुं शक्यते। पणधातोः अप् पण इति सिद्ध्यति। षष्ठीतत्पुरुषः एव युज्यते। शाकपणः, शाकस्य पणः शाकपणः, पण इत्यत्र पण इति धातोः अप् प्रत्ययः। तत्र मूले कथयति व्यवहारार्थं मूलकादीनां, तत्र आदौ व्याख्यातारं पश्यामः। व्यवहारार्थमिति विक्रयार्थमित्यर्थः। व्यवहारस्य कोऽर्थः? विक्रयः। व्यवहारार्थं मूलकादीनां परिमितः मुष्टिः बध्यते, सः अस्य विषयः। अद्यत्वे विदृश्यते वस्तुतः। आपणं गच्छामः, तत्र शाकविशेषस्य अथवा मूलकादीनां मुष्टिः बध्यते। तत्र परिमाणः क्रियते, नाम परिमापनं क्रियते। एकस्यां मुष्ट्यां यावन्ति मूलकानि आयान्ति अथवा यावन्ति शाकानि आयान्ति, तावत् परिमितस्य शाकस्य एतावत् मूल्यम् इति। अतः तत्र व्यवहारः भवति शाकपणः, मूलकपणः इति। कस्मिंश्चित् निश्चिते परिमाणे बद्धस्य शाकस्य मूलकादिकस्य वा व्यापारविशेषः इति। व्याख्याता कथयति पण्यते विक्रयार्थं बध्यते मुष्टिमात्रमिति कर्मण्यण। एवं खलु। परन्तु अयं कर्मण्यण क्व उच्यमानः वर्तते तत्तु द्रष्टव्यम्। पण्यते विक्रयार्थं बध्यते, व्यवहारार्थं मूलकादीनां परिमितः मुष्टिः बध्यते, सः अस्य विषयः। परन्तु कर्मण्यण् इति यद् उच्यमानं वर्तते खलु, सः अण् कस्मिन् उदाहरणे उच्यमानः अस्ति इति न ज्ञातं मया। पण्यते विक्रयार्थं बध्यते मुष्टिमात्रम् इति कर्मणि अण्, अथवा कर्मणि लकारः बध्यते इत्यत्र वा तत्त्वबोधिन्याम् अयं प्रसङ्गः क्वापि अस्ति वा? नास्ति इत्येव भाति न वा? यतः कर्म अणः तु प्रसङ्गः एव नास्ति। नित्यं पणः परिमाणे इत्यनेन तु अप् उच्यते। मूलकादीनां पणः इति विग्रहः इति तु अवगम्यते। तर्हि पण्यते विक्रयार्थं बध्यते इति चेत् तर्हि पण् इति उपपदपूर्वकात् बन्धधातोः अण् इति अस्य विवक्षा अस्ति वा अथवा का विवक्षा अस्ति इति न ज्ञायते। यतः अण्णन्तः प्रयोगः कश्चन मूले अपि न दृश्यते न वा? तत्रापि व्यवहारार्थं मूलकादीनां परिमितः मुष्टिः बध्यते, सः अस्य विषयः। क्षन्तव्यः। एषः प्रत्युदाहरणचर्चाम् आरब्धवान् अस्ति। मूले मया न दृष्टम्। अधुना पश्यन्तु। परिमाणे किं पाणः, तर्हि तत्र पण्यते विक्रयार्थं बध्यते मुष्टिमात्रमिति कर्मण्यण् क्व
पाणः, परन्तु कर्म नास्ति खलु तत्र। शाकपाणः इति वा वक्तव्यं तर्हि। अतः पाणः इति अस्ति चेत् तर्हि तत्र तु घञ् इत्येव वक्तव्यं वस्तुतः। परिमाणार्थाभावे घञ् इत्येव वक्तव्यम्। अतः अणः प्रसङ्गः न। कर्मण्यनित्ये तस्य कृते कर्मरूपम् उपपदं खलु अपेक्षितं भवति। अतः नितराम् एषा पङ्क्तिः व्याख्यातुः चिन्तनीया इति मया अनुभूयते। शेखरे एतादृशं किमपि उक्तमस्ति वा इति एकवारं पश्यामि। आम्, शेखरमपि पश्यन्नस्मि, तत्र तु इदं सूत्रमेव न व्याख्यातमस्ति। अतः नूनम् अत्र व्याख्याता भ्रान्तः अस्ति, नास्ति संशयः। अथवा तस्य पुरतः तादृशः पाठः स्यात् यत् तत्र शाकपाणः मूलकपाणः इति प्रयोगः स्यात्, परन्तु अत्र यद् मूलम् अस्माकं पुरतः वर्तते पाणः, तत्र तु अणः प्रसङ्गः सूत्रं नास्ति, पक्षे घञ् एव तत्र वक्तव्यः इति भवतु। कदाचित् अहं भ्रान्तः स्यां, मया व्याख्यातुः पङ्क्तिः अवगन्तुं न शक्ता, तर्हि कृपया भवन्तः सुधीयश्रोतारः प्रार्थ्यन्ते यत् मां परिष्कुर्वन्तु, मां बोधयन्तु च इति। अस्तु, ततः अग्रिमं सूत्रमेव अधुना तत्र पठनीयं वर्तते। एतत् सूत्रगतः तु विशेषसम्पन्नः। मूले व्याख्यायाञ्च सूत्रं दृश्यते, मदोनुपसर्गे इत्यस्ति। तत्र मदः इति पञ्चम्यन्तं वर्तते, अनुपसर्गे इति सप्तम्यन्तं वर्तते, सप्तमीविभक्तेः एकवचनान्तं वर्तते। तत्र भावे इति अनुवर्तते, अकर्तृचकारके संज्ञायाम् इत्यतः अकर्तृचकारके इति अनुवर्तते। ऋदोरपि इत्यतः अपि इति धातोः प्रत्ययः परश्च एतच्च अत्र लभ्यते, अधिकारत्रयम्। व्याख्याता सूत्रार्थं कथयति, उपसर्गे उपपदे मदेरबित्यर्थः। एवं खलु, मदधातोः अपिति प्रत्ययः भवति। धनमदः, तर्हि तत्र धन इति उपपदात् मदधातोः तत्र अपप्रत्ययः। एवं किल, तत्र धनेन मदति इति किमपि अथवा युक्तियुक्तः विग्रहः कश्चन द्रष्टव्यः। तत्र धन इति उपपदात् मदधातोः अपि सति धनमदः इति सिद्ध्यति। उपसर्गे तु उन्मादः इति कथयति। उपसर्गः यदि उपपदभूतः वर्तते तदा तु तदा घञेव इति भावः। सर्वत्रापि इदम् अस्माभिः उपपदसमासस्य प्रपञ्चनं क्रियमाणं वर्तते। सम्यक्, ततः अग्रे पठामः। अग्रे सूत्रं वर्तते, अग्रिमं सूत्रं व्याख्यात्रा त्यक्तम् इति भाति। नैव त्यक्तम् अस्ति। प्रमदसम्मदौ इति व्याख्याता इङ्गितं करोति। मूलं पश्यामश्चेत् प्रमदसम्मदौ प्रमदसम्मदौ हर्षे इति अस्ति। मदोनुपसर्गे इति सूत्रानन्तरं। तर्हि प्रकृते प्रमदसम्मदौ इति प्रथमविभक्तेः द्विवचनान्तं भवति। हर्षे इति तत्र सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र अनयोः द्वयोः शब्दयोः निपातनं क्रियते। व्याख्याता कथयति, प्रमदसम्मदौ प्रमदसम्मद एतौ अबन्तौ निपात्येते हर्षे गम्ये। कन्यानां प्रमदः कोकिलानां सम्मदः इत्युदाहरणम्।
एवं खलु कथयति प्रसमोर्मदो हर्षे इत्येव सिद्धे निपातनं रूढिपरिग्रहार्थम् इति कथयति। निपातनं तु अत्र रूढेः ग्रहणाय नाम कदाचित् प्रकृतिप्रत्ययद्वारा अत्र अपेक्षितः अर्थः साक्षात् नापि लभ्येत, परन्तु हर्षार्थे उभयोः ग्रहणमत्र भवतु, तदर्थम् अत्र निपातनं कृतं वर्तते इति भावः। एवं खलु। अपि च भावे कर्तृजकारके इत्यादिकं प्रायः भावविषयः एव अत्र सम्बध्यते इति भाति। मूले कथयति हर्षे किं प्रमादः सम्मादः। हर्षविषयः यदि न गम्यते तदा तु घञ् भवति, प्रमादः सम्मादः इत्येव भवति इति भावः। एवं खलु इति। ततः अग्रिमं सूत्रं पठामः। समुदोरजः इति व्याख्याता इङ्गितं करोति। मूले तु सूत्रमस्ति समुदोरजः पशुषु। समुदोरजः तत्र पदच्छेदं यदि कुर्मः तर्हि सूत्रे समुदोः इति सप्तमी विभक्तेः द्विवचनान्तम्, अजः इति पञ्चम्यन्तम्, पशुषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। भावे अकर्तृचकारके संज्ञायां ऋतोरपित्यतः अपु धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तत्र व्याख्याता कथयति समुदोः अजः इति छेदः, नाम सम च उद च समुदौ तयोः समुदोः एवं सप्तम्यन्तं भवति। सप्तम्यन्तस्य अस्य एवं विग्रहः भवति। सूत्रार्थं व्याख्याता कथयन्नस्ति सम् उत् अनयोः उपपदयोः इत्यर्थः। इत्यस्ति। एवं खलु। तर्हि अनयोः उपपदयोः किम्? अज इति धातोः तत्र अप् इति प्रत्ययः भवति। मूले कथयन्नस्ति सम्पूर्वः अजिः समुदाये, उत्पूर्वः प्रेरणे, तस्मात् पशुविषयकात् अप् स्यात् इति अर्थः उच्यमानः वर्तते। मूले एव अर्थः सुस्पष्टतया उक्तः वर्तते इति कृत्वा व्याख्यात्रा तत्र पुनः अर्थकथनं न कृतं। सम्यक्। ततः घञपोः अघञपोः इत्युक्तेः विभावो न क्व अजेर्व्यघञपोः अजेः वि अघञपोः इत्युच्यते खलु। अतः विभावः अत्र न भवति। सम्यक्। तर्हि सम उपपदात् अजधातोः तत्र अप् भवति। समजः कोऽर्थः? पशूनां सङ्घः मूले अस्ति। पशुषु इत्युक्तं खलु। उदजः कोऽर्थः? पशूनां प्रेरणं। पशुषु किं? समाजो ब्राह्मणानाम्, उदाजः क्षत्रियाणाम्। उदाजः क्षत्रियाणां प्रेरणं, पश्वर्थः अत्र नास्ति। अतः समाजः उदजः, समाजः उदाजः, अपः घञः च भेदकारणात्, प्रत्ययभेदकारणात् अर्थभेदः अत्र अवगन्तव्यः। यद्यपि अर्थः शब्दः अर्थः च आदौ वर्तते, अस्माभिः तु तस्य व्याख्यानम् अन्वाख्यानं क्रियते तावदेव। एवं खलु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीमग्रिमं सूत्रं पठामः। तत्र मूले व्याख्यायाञ्च दृश्यते सूत्रम् अक्षे शुक्लः इति।
तत्र अक्षेषु इति सप्तम्यन्तं, सप्तमी विभक्तेः बहुवचनान्तं भवति। ग्लाहः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र आम्, किं किम् अनुवर्तते इति चेत् तद् भावे अकर्तृचकारके तु अनुवर्तते वा न वा इति द्रष्टव्यं। प्रत्ययः परश्च इत्यादिकं सर्वं व्याख्याता कथयति अक्षशब्दे उपपदे इत्यर्थे अक्षेष्विति बहुवचन अनुपपत्तिरित्य आह अक्षशब्देनेति। अक्षशब्देन देवनं लक्ष्यते, लक्ष्यते प्रायेण देवनस्य अक्षसाध्यत्वादिति भावः इत्यस्ति। देवनं नाम क्रीडाविशेषः न वा? नाम प्रकृते वस्तुतः शब्दस्य सिद्धस्य निपातनं कृतं वर्तते। किं ग्लहः इति साधनीयं वर्तते। तद् कथयन्नस्ति, मूले कथयन्नस्ति। अक्षशब्देन देवनं लक्ष्यते, नाम द्यूतक्रीडा लक्ष्यते। तत्र यत् पणरूपेण ग्राह्यं तत्र ग्लहः इति निपात्यते। तद्व्याख्याता अपि कथयति लक्ष्यते इति प्रायेण देवनस्य अक्षसाध्यत्वादिति भावः। तत्रेति देवने इत्यर्थः, पणरूपेण इति देवने जितवते, पराजितेन देयं द्रव्यं पणं, तेन रूपेण ग्राह्यं यद्द्रव्यं तस्मिन् कर्मणि ग्रह उपादाने इति धातोः ग्रहवृद्धिनिश्चयमश्च इति अप्रत्ययान्तः कृतलत्वः ग्लह शब्दः निपात्यते इत्यर्थः। गृहुग्रहणे इत्यत्र तु ग्लह च इति पठितं। तत्र ग्रहेः अप्रत्ययः निपात्यते घञपवादः इति खलु इति विशिष्टाः केचन विचाराः अत्र कृताः। वस्तुतः मुख्यः विषयः अत्रत्यः ग्लह इति शब्दः अक्षार्थे निपात्यते। धातुः मूलतः ग्रह इति, तस्य च रेफस्य लत्वम् अत्र निपात्यते इति कस्मिन् अर्थे द्यूतक्रीडायाम् इति विशेषः अत्र दृष्टः। ततः अक्षस्य ग्लहः इति उदाहरणं यद् मूले उक्तं तत्र व्याख्याता कथयन्नस्ति अक्षक्रीडायां पणत्वेन ग्राह्यमित्यर्थः। नाम यद् ग्राह्यं, भोः भवान् अधुना पराजयं प्राप्तवान् खलु, अतः अधुना भवता मम कृते एतावद्धनं द्रव्यम् अथवा यत्किमपि अस्माभिः क्रीडातः पूर्वं निश्चितम् आसीत्, आम् यदि कोऽपि पराजयं प्राप्नोति तर्हि तेन एतदेतत् द्रव्यं देयं भवति इति। अक्षस्य ग्लहः। ततः अग्रे कथयति पणोक्षेषु ग्लहः इत्यमरः कोशोदाहरणमपि ददाति। कथयति अत्र देवनत्वरूपेण देवनम् अक्षशब्दस्य लक्ष्यं न त्वक्षदेवनं न तु अक्षदेवनत्वेन इति अभिप्रेत्य उदाहरति। व्यात्युक्षीमि इति मूले पङ्क्तिः पठनीया। माघकाव्यपङ्क्तिः भवति एषा। पश्यन्तु मूले व्यात्युक्षीम् अभिसरणग्लहाम् अदीव्यन् इति। नाम अभिसरणग्लहां व्यात्युक्षीम् इत्याख्यां क्रीडाम् अदीव्यन् क्रीडितवन्तः इति भावः। अत्र व्याख्यातरा विस्तरेण विवेचनं क्रियमाणम् अस्ति, तदेकवारं पश्यामः। पुनः किम् उक्तवान् पश्यन्तु अत्र देवनत्वरूपेण देवनम् अक्षशब्दस्य लक्ष्यं न तु अक्षदेवनत्वेन इति अभिप्रेत्य उदाहरति। नाम अत्र नाम क्व सूत्रे इति भावः। व्यात्युक्षीमिति माघकाव्यस्थमिदं सम्यक् अग्रे कथयति
दिवस्तदर्थस्य इति करणस्य कर्मत्वाद्वितीया। क्व अत्र अभिसरणग्लहाम् इत्यत्र अपि च व्यात्युक्षीम् इत्यत्र द्वितीया कथमिति कथयन्नस्ति। अभिसरणग्लहाम्, अभिसरणं चौर्यसुरतार्थम् अभिगमनं, तदेव ग्लहः पाणरूपेण ग्राह्यं द्रव्यं यस्याः ततः विधां व्यात्युक्षीम् उक्षसेचने, व्यात्युक्षीम् इत्यत्रापि कथयति। उक्षसेचने परस्परं जलसेचनं व्यात्युक्षी तया इत्यर्थः। कर्मव्यतिहारेण च स्त्रियामिति णचक्व व्यात्युक्षीति शब्दे। व्यात्युक्षशब्दात् णचस्त्रियाम इति स्वार्थे ऐ तद्धितः आदिवृद्धिढ्ढाण इति ङीप्। तत्सर्वं पूर्वमेतादृशः प्रयोगः पठितः खलु। कथयति क्रीडायां जितवते पुंसे अभिसरणमेव पणत्वेन समयबन्धं कृत्वा प्रवृत्तेन परस्परजलसेचनेन अक्रीडन् इति यावत् इति अर्थः उदाहरणस्य। अत्र जलक्रीडायाम् अभिसरणात्मकपणस्य अक्षसाधनकत्वाभावेपि ग्लेः इति जातमस्ति, ग्लेः इति कथनीयम्। ग्लेः भवत्येव सूत्रे अक्षशब्देन देवनसामान्यस्य विवक्षितत्वात्। अक्षक्रीडायाः एवं विवक्षितत्वे तु इह ग्लेः अप् न स्यादिति भावः। इति माघकाव्य उदाहृतस्य अक्षग्लहाम् इति प्रयोगे प्रयुक्तस्य ग्लह इति शब्दस्य विषये अर्थचिन्तनं व्याख्यातः सूत्रानुरोधेन कृतम्। प्रत्युदाह्रियते अक्षेषु किमिति पादस्य ग्रहः। अक्षेषु किमिति कथयति देवने किमित्यर्थः, पादस्य ग्रहः इति कथयति वन्दनाद्यर्थम् इति भावः। कथयति अत्र ग्रहधातोः ग्रहवृद्धिनिश्चितमश्चेत्यप न तु लत्वं न भवति इति भावः। ग्रहेस्तु घञ् पादस्य ग्लाः इत्येव इत्यपि अस्ति। यदि ग्लः धातुः प्रयोक्तव्यः तदा ग्लाः घञ् परतः, ग्राहः ग्लाहः वा इति। ग्रहधातोः तत्र नाम अक्षेषु अर्थे गम्यमाने अक्षार्थे गम्यमाने तु लत्वं भवत्येव निपातनात् इति भावः। इति अयमत्र कश्चन विशेषो भवति। ततः अग्रे पश्यामः, अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते। प्रजने सर्तेः, सर्तेः इति विसर्गः अस्ति एवमेव। मम पुस्तके मूले लुप्तैव दृश्यते, योजनीयः। प्रजने सर्तेः, प्रजने इति सप्तमी विभक्तेः एकवचनान्तं भवति। सर्तेः इति पञ्चमी विभक्तेः एकवचनान्तं वर्तते। स्थिपानिर्देशः अत्र कृतः वर्तते। भावे अकर्तृचकारके संज्ञायां ऋदोरपितः अपधातोः प्रत्ययः परश्च एते अधिकाराः अत्र लभ्यन्ते। समीचीनं। तत्र सूत्रार्थः द्रष्टव्यः। आदौ प्रजनं नाम किं तदुच्यमानं वर्तते। प्रथमगर्भग्रहणं प्रजने वीयतेः इति तत्रापि पठितं खलु पूर्वं, ण्यन्ते वा क्वचित् पठितं। तर्हि प्रजनं प्रथमगर्भग्रहणं, प्रशब्दः आद्यर्थकः, प्रथमं जायते इति भावे घञ् प्रजन इत्यत्र। जनीवध्योश्चेति नोपधः वृद्धिरिति भावः, क्व प्रजन इति शब्दे इति भावः। सूत्रार्थं कथयति प्रजनार्थकात् सृधातोः अप्स्यादिति फलितम्। सम्यक्
इति अर्थः भवति इति भावः। गमाम् उपसरः इति उदाह्रियते। नाम इति उपसर्गात् सृधातुः अप् भवति, गुणः भवति। तत्र उपसरः इति उदाहरणं सिद्धं भवति। अपि गुणः भवति रपरस्य तावदेव। नाम तत्र गावः ये सन्ति तेषां प्रथमपर्याये गर्भधारणम् इति भावः। कथमिति मूले कथयति। कथम् अवसरः प्रसरः इति न वा? तत्र प्रजने वीयतेः इत्यत्र कथं नाम इत्यत्र किमुक्तं नाम प्रजने गम्यमाने सृधातोः अप् भवति, परन्तु अवसरः इत्यत्र प्रजनार्थः भवति वा? न खलु। प्रसरः इति वा प्रजनार्थः अस्ति वा? न खलु। तद् व्याख्याता कथयति उपसरणं प्रसरणम् इत्यर्थे प्रजन अप्रतीतेः अवभावात् घञ् उपधः वृद्धिः स्यादित्याक्षेपः समाधत्ते अधिकरणे इति मूले। अधिकरणे इति मूले उक्तं खलु। अधिकरणे पुंसि संज्ञायान्ति घः कथयति उपसरति अस्मिन् इति प्रसरति अस्मिन् इति च अधिकरणकारके काले अर्थे पुंसि संज्ञायां घः प्रायेण इति घः प्रत्ययः इत्यर्थः। परन्तु उपसर इति नास्ति खलु मूले। विचारः प्रचलति अवसर इति इत्येतद् विषये। तदेव व्याख्यात्र उपसरणं प्रसरणम् इति कथमिति एतदनन्तरम् उपसरणम् इति कृतं खलु। तत्र अवसरणम् इति वक्तव्यं वस्तुतः। यथा अस्माकं पुरतः मूले यः पाठः वर्तते तत्र उप इति नास्ति न वा? तत्र अव इति अस्ति। नाम यत्र शङ्का कृता वर्तते इति भावः। अतः इदं परिष्करणीयं भवेत् इति मम भाति। उपसरः इति तु उदाहरणमस्ति एव खलु। अस्माभिः तु अवसर अपि च प्रसर इत्यनयोः विषये चिन्त्यमानं वर्तते। अतः तत्र पुंसि संज्ञायां घः प्रायेण इति घः प्रत्ययः भवति। तच्च अस्माभिः अनुपदमेव अग्रे स्फुटीकरिष्यते। एवं खलु। अग्रे आगमिष्यति, तदग्रे पठिष्यते इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे पठामः। व्याख्याता अग्रिमं सूत्रं प्रति इङ्गितं करोति। ह्वस्सम्प्रसारणं च मूले पश्यामश्चेत् ह्वस्सम्प्रसारणं च न्यभ्युपविषु इति दृश्यते सूत्रम्। ह्वः इति तत्र षष्ठ्यन्तं भवति। सम्प्रसारणविधानपक्षे षष्ठ्यन्तम्, इतः परतः अप्रत्ययविधानपक्षे पञ्चम्यन्तमपि अत्र ग्राह्यं व्याख्यानात्। सम्प्रसारणमिति प्रथमान्तं, च इति अव्ययपदं, न्यभ्युपविषु इति प्रथमाविभक्तेः बहुवचनं, निश्च अभिश्च उपश्च, न्यभ्युपाः नैव निश्च अभिश्च उपश्च विश्च, न्यभ्युपवयः तेषु न्यभ्युपविषु। तदेव व्याख्याता कथयति। सूत्रार्थं कथयन्नस्ति, पश्यामः। नि अभि उप वि येषु चतुर्षु उपपदेषु ह्वयतेः अप् स्यात् सम्प्रसारणं च। एवं खलु। ह्व इति धातोः अप् इति प्रत्ययः भवति।
सम्प्रसारणं चापि भवति इति भावः। घञोपवादः, घञ अयमपवादो भवति। निहवः इत्यस्य प्रथमम् उदाहरणं। नि उपसर्गपूर्वात् हवे इति धातोः अप् धातोः तदेव व्याख्यातः अप् वस्य सम्प्रसारणं पूर्वरूपं सम्प्रसारणम् उकारः पूर्वरूपं तस्य गुणावादेशौ एवं खलु पूर्वरूपत्वेन उ इत्येव लभ्यते खलु हु निहु आ गुणः निहो आ अवादेशः निहव निहवः सम्यक् इति अस्ति। कोऽर्थः निहवः इत्यस्य इति चेत् तदर्थं कोशः एकः उपायः अपरस्तु उपायः वाङ्मये प्रयोगः। निहवः वाचस्पत्यं द्रष्टव्यं शब्दकल्पद्रुमेदो न दृश्यते वाचस्पत्ये अस्ति नैव आह्वाने आह्वानविशेषः एव अत्र अर्थः दृश्यते। अस्तु ततः अभिह्वः अभीति पूर्वकता क्षन्तव्यम् अभिहवः अभिपूर्वकत्वात् दृश्यते। तर्हि अयमपि आह्वानार्थे एव वा इति आभिमुख्येन आह्वानम् अभिहवः इति भवति इति कोशे उच्यते। उपहवः तत्र उपहव इत्यस्य अर्थः उक्तः वर्तते आह्वानम् इत्येव। अस्तु ततः अग्रिमम् उदाहरणमस्ति विहवः विशेषेण आह्वानमिति वा। तथापि एकवारं कोशः तु द्रष्टव्यः। विहवः नास्ति तदेव एतादृशः एव कश्चन अर्थः द्रष्टव्यः विशेषेण आह्वानं वा अथवा विगतम् आह्वानं यत्र इति वा। एषु किं नाम एषु एते एव उपसर्गाः उपपदत्वेन अपेक्षिताः। अन्यश्चेत् अप् न भवति घञ् भवति। प्रह्वायः तत्र कथयति प्रह्वाय इति घञ् वृद्ध्यायादेशौ एवं खलु तत्र धातुः ह्वे इति भवति। तत्र नाम घञ् परतः वृद्धिः भवति। प्रह्वै आयादेशः प्रह्वाय अप्रह्वाय विभक्तिकार्ये कृते प्रह्वायः इति भवति। प्रकृष्टतया आह्वानक्रिया वा इति अथवा अर्थान्तराय कोशः द्रष्टव्यः भवेत् इति अत्र विशेषः वर्तते। अग्रिमं सूत्रम् अधुना पठामः। मूले व्याख्यायां च अग्रे सूत्रं दृश्यते आङ्युद्धे इति। आङि इति सप्तमी विभक्तेः एकवचनान्तं भवति। युद्धे इति अपि सप्तमी विभक्तेः एकवचनान्तमेव भवति। प्रकृते भावे अकर्तृकारके संज्ञायामिति ऋदोरपि ततः अप् ह्वसम्प्रसारणं च नभ्युपविशु इतः ह्वः सम्प्रसारणं च इति धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तत्र उच्यते सूत्रार्थः द्रष्टव्यः वर्तते। व्याख्यातः आङि उपपदे ह्वयतेः अपसम्प्रसारणं च युद्धे वाच्येत्यर्थः। आहूयन्ते अस्मिन् इति आहवः अधिकरणे अत्र अप् कोऽर्थः युद्धम् इति भावः। आहवः अर्थात्
युद्धम् एवं खलु निहव इत्यादिवदेव प्रक्रिया सम्प्रसारणं पूर्वरूपम् इत्यादिकं सर्वं भवति धातोः गुणः सम्प्रसारणानन्तरं धातोः गुणः अवादेशादिकं च सर्वं भवति युद्धे किम् आह्वायः युद्धार्थः यदि न विवक्षितः तदा तु घञ् एव भवति यतः प्रह्वाय इति साधितं तद् आह्वाय इति तावदेव उपसर्गभेदः इति अग्रिमं सूत्रं पठामः निपानमाहावः इत्यस्ति तत्र निपानम् इति प्रथमाविभक्तेः एकवचनान्तं भवति आहावः इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति तत्र व्याख्याता कथयति आहाव इति निपात्यते निपानं चेत् वाच्यमित्यर्थः फलितमाह आङ् पूर्वस्य इति मूले पश्यन्तु किं निपातितमिति आङ् पूर्वस्य ह्वयतेः सम्प्रसारणम् अप् अवृद्धि इति उक्तं खलु अप् अर्थात् अप्रत्ययः वृद्धिः च वृद्धिश्च उदकाधारश्चेत् वाच्यः निपानम् अर्थात् उदकाधारः जलाधारः चेत् वाच्यः तदा एव इति भावः इति कश्चन विशेषः अत्र उदकाधारः नाम जलकूपः वा जलाशयो वा इति भावः आहाव इति शब्दः तदेव तर्हि स्पष्टम् आहाव इति शब्दः कूपः वा जलाशयो वा सरोवरः वा उदकाधारः कश्चन भवेत् तावत् सः कोऽपि भवितुम् अर्हति अतः सः आहाव इति पदवाच्यः सम्यक् तर्हि अपि परतः वृद्धिः न प्राप्नोति स्म परन्तु एतेन वृद्धिः कृता सम्प्रसारणमपि भवति पूर्वरूपादिकं सर्वं भवति वृद्धिः अत्र निपात्यते आहावः निपानमाहावः तर्हि अर्थात् निपानम् आहावः इति उभयोः अर्थसाम्यं भवति उदकाधारः नाम जलाशयविशेषः इति भावः इति अत्र कश्चन विशेषः भवति सूत्रे इदानीं वयम् अग्रिमं सूत्रं पठामः अग्रे सूत्रस्य विषये व्याख्यात्रा किमपि मूले यदस्ति वयं तदेव पठामः भावेनुपसर्गस्य इति भावे इति सप्तम्यन्तम् अनुपसर्गस्य इति षष्ठ्यन्तं न उपसर्गः अनुपसर्गः तस्य अनुपसर्गस्य रुदोरपित्यतः वस्सम्प्रसारणजन्यभ्यो विषुम् इत्यतः वस्सम्प्रसारणं च इति अनुवर्तते धातोः प्रत्ययः परश्च सूत्रार्थः उच्यते मूले अनुपसर्गस्य ह्वयतेः सम्प्रसारणम् अप् च स्याद् भावे भावार्थे एवं खलु यतः युद्धार्थः पूर्वमागतः खलु निपानार्थोपि पूर्वमागतः मध्ये भावार्थः व्यवहितः अभूत् अतः पुनः भावग्रहणं कृतं स्यादिति मम भाति अस्तु तत्र हवः इति साध्यते एवं खलु तावदेव तर्हि ह्वे इति धातोः अप् सम्प्रसारणादिकं सर्वं भवति तदेव भावे नाम क्रियामात्रार्थे ह्वे इति धातोः यः क्रिया अवगम्यते यः व्यापारः अवगम्यते स एव अर्थः अस्य निष्पन्नस्य तत्र अबन्तस्य अपि भवति इति भावः हवः तावत्
अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। हनश्च मूले पश्यामश्चेत् सूत्रं दृश्यते। हनश्च वधः इति भवति। तत्र हनः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। च इति प्रथमान्तं भवति, वधः इत्यपि प्रथमान्तं भवति। भावेनुपसर्गस्य एतस्य अनुवर्तनं भवति। धातोः प्रत्ययः परश्च एतत् च लभ्यते। व्याख्याता चकारो व्युत्क्रमः क्रमवैपरीत्यार्थः इति भावः। तदाह वधादेशश्चेति अन्तोदात् अस्तु मूले पश्यन्तु। अनुपसर्गात् हन्तेः भावे अप्स्यात् एवं खलु। वधादेशश्चान्तोदात्तः इति सूत्रे वध इति वध इत्यन्तोदात्तस्य उच्चारणादिति भावः तद्व्याख्यानात् एवमस्ति। कथयति यद्यपि स्वतन्त्रवधेः एव घञर्थकविधानमिति सिद्ध्यति तथापि अनुपसर्गादिति विशेषं वक्तुमिदम् अनुपसर्गादित्यपि अनुवर्तते इति च ग्रहणसामर्थ्यात् इति भावः। कथयति वस्तुतः वधिः स्वतन्त्रः नास्त्येवेति शब्देन्दुशेखरे, नाम वधिः धातुः स्वतन्त्रः नास्ति इति शब्देन्दुशेखरकारः प्रपञ्चयति। एवं खलु। तर्हि उदाहरणं किं? घातः वधेन दस्युं चाद्घञ घातः। कः अभिप्रायः मध्ये वधेन दस्युम् इति वक्तव्यस्य? नाम इदं वेदे उक्तम् उदाहरणमेव वर्तते। तद् व्याख्याता कथयनस्य वधेन दस्युमिति। ऋग्वेदस्थोऽयं मन्त्रः स्वरप्रदर्शनाय पठितः अन्तोदात्तस्वरः अत्र भवति इति भावः। इदमेव उदाहरणं, वधेन इत्येव उदाहरणं। हनधातोः अप् प्रकृतसूत्रेण अपि च वधादेशः अतो लोपः इत्यनेन आदेशस्य अकारस्य लोपः वधः इति सिद्ध्यति। चाद् घञ्, अतः घञ् अपि भवति। चकारात् घञ् इति स्वीक्रियते। घात इति हनस्थोचण्णलोः इति तत्त्वं नकारस्य तत्र तकारः भवति। चोः कुघिण्यतोः इति कुत्वम् एवं खलु। घात इति सिद्ध्यति। वस्तुतः हकारस्य कुत्वं तु होहन्तेर्निम्नेषु इत्यनेन वक्तव्यं न वा? एवं किल। चस्य जस्य च कुत्वं स्यात् घिति णिति च प्रत्यये परतः वा न वा? अतः हनधातौ आदौ चकारः जकारः वा कुत्र अस्ति इति एतं पृच्छेम। अतः सयोः कुघिण्यतोः इति कुत्वम् इति वदन् भ्रान्तः अत्रापि। हनस्थोचिण्णलोः नैव होहन्तिर्निम्नेषु इत्यनेन कुत्वं वक्तव्यं। हनस्थोचिण्णलोः इत्यनेन तत्त्वं तत्तु सत्यम् एवं खलु। अतः इदम् अत्र सिद्ध्यति। एतत् सूत्रगतः च विशेषः अयं भवति। अग्रिमं सूत्रं पठामः। मूर्तौ घनः इति अस्ति मूले व्याख्यायां च सूत्रं। मूर्तौ इति सप्तम्यन्तं, घनः इति प्रथमान्तं। तत्र भावे इत्यनुवर्तते। भावे च अनुपसर्गस्य इत्यतः। रूदोरप् इत्यतः अप्, हनश्च वधः इत्यतः हनः, धातोः प्रत्ययः परश्च एते च लभ्यन्ते। तत्र मूले कथयति मूर्तिः अर्थात् काठिन्यम्। अर्थात् इति नोक्तं मूले, तद् मया स्पष्टतार्थमुच्यमानं वर्तते। मूर्तिः काठिन्यं तस्मिन्नभिधेये हन्तेरप् स्यात्। घनश्चादेशः एवं खलु। अतः तत्र अभ्रस्य घनः, अभ्रघनः
अभ्रः नाम मेघः, तस्य घनः नाम घनीभूतत्वम्। अतः हनधातोः अप् अस्य घनादेशः, घन अतोलोपः इति न अकारलोपः, घन इत्येव सिद्ध्यति। अभ्रघनः। अभ्रस्य काठिन्यम् इत्यर्थः, भावे इत्येन वर्तते। अस्तु, कथमिति मूले पश्यतु। कथं सैन्यवघनम् आनय इति। एवं खलु? क्षन्तव्य, सैन्य इति नास्ति खलु, अहम् अशुद्धं पठामि। सैन्धवघनम् आनय इति। कथयति? सैन्धवकाठिन्यस्य आनयन अन्वय असम्भवात् इति भावः समाधत्ते। धर्मशब्देन धर्मी लक्ष्यते। कः अभिप्रायः? नाम इदानीं काठिन्यं यद् वर्तते तस्य तु आनयनं न शक्यते खलु। नाम काठिन्यं तत्र कश्चन भावविशेषः वर्तते। तर्हि धर्मशब्देन धर्मी लक्ष्यते खलु। सैन्धवघनम् आनय, तर्हि काठिन्यरूपः धर्मः यस्मिन् धर्मिणी अस्ति तं धर्मिणम् आनय इति भावः। सैन्धवशब्दात् अत्र यदि अश्वः लक्ष्यते तर्हि अश्वगतं काठिन्यं नाम तस्य दार्ढ्यं यस्मिन् अश्वे अस्ति तादृशम् अश्वम् आनय इति भावः। लवणार्थः यदि स्वीकृतः तर्हि लवणगतं काठिन्यं नाम काठिन्ययुक्तं लवणम् आनय इति भावः। एवं खलु इति अभिप्रायः। नाम एवं रीत्यापि अर्थसमन्वयनेन प्रयोगाः साध्यन्ते इति भावः। सम्यक्। अग्रिमसूत्रं पठामः। अग्रे सूत्रं भवति अन्तर्घनो देशे, मूले व्याख्यायाञ्च। अन्तर्घनः इति प्रथमान्तं, देशे इति सप्तम्यन्तं भवति। व्याख्याता कथयति देशविशेषे वाच्ये अन्तरित्युपपदे हन्तेरप्रकृतेर्घनादेशश्च इत्यर्थः। मूले अपि उक्तं खलु। वाहिकग्रामविशेषस्य समुज्ञेयम् अन्तर्घणः इति पाठान्तरं कथयति। निपातनात् पूर्वपदार्थसंज्ञायामिति नत्वा भावः, क्वचित् अन्तर्घणः इत्यपि दृश्यते इति भावः। नाम वाहिकानां ग्रामविशेषस्य एषा संज्ञा वर्तते इति भावः। निपातनात् एव अयमपि शब्दः सिद्धः भवति इति। एवं खलु। वाहिकः क्षत्रियप्रभेदविशेषः, अद्यतनभाषायां जाट् इत्यपि वदन्ति। अतः इति भवति। भवतु। इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते। व्याख्याता इङ्गितं करोति अगारैकदेशे, मूलं पश्यामश्चेत् अगारैकदेशे प्रघणः प्रघाणश्च इत्यस्ति। सम्यक्। तत्र अगारैकदेशे सप्तमी विभक्तेः एकवचनान्तं भवति। प्रघणः इति प्रथमान्तं भवति, प्रघाणः इत्यपि प्रथमान्तं भवति, च इति तु अव्ययं भवति। एवं खलु। प्रकृते भावे कर्तृकारके धातोः प्रत्ययः परश्च मूर्तौ घनः इत्यतः घनः, हनश्च पदः इत्यतः हनः, अप्। एवं खलु। रुदोरप् इति अप् च अनुवर्तते। तत्र सूत्रार्थविषये चिन्तनं कर्तव्यमस्ति। व्याख्याता सूत्रार्थं कथयिष्यति, तं वयम् अग्रिमे पाठे एव पठिष्यामः। अस्मिन् सूत्रे च के भवन्ति विशेषाः इतोपि ससिद्धान्तम् अग्रिमे पाठे वयं ज्ञास्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिधरहरिदिवन्तोष्टूयमानोऽप्यगुणो विभुरविजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र 9मः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।